हरि ओं नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतम्। वयं श्री अरविन्दस्य श्रीमाता दि मदर् इति आङ्ग्लपुस्तकस्य संस्कृतानुवादं परिशीलयन्तः स्मः। तत्र दिव्यमातुः शक्तिः कीदृशी भवति, कथं भवति, तस्याः शक्तेः विषये अस्माकम् अध्ययनं प्रचलति। तत्रैव पूर्वं प्रत्येकं लोकः खलु किमपि ईदृशं वस्तु यत् तया स्वदिव्य अन्तर्दर्शने दृष्टं शक्तिसौन्दर्यमये निजहृदये धारितं स्वीय आनन्दे सृष्टं च। सा स्वीय आनन्दे सर्वं सृष्टवती सृजन्ती अस्ति इति वयं ज्ञातवन्तः। अग्रे तत्र भागद्वयं समाप्तं दिव्यमातुः शक्तीनां विषये। तत्र इतोपि तृतीये भागे इदानीम् अस्माकम् अध्ययनं प्रचलति। किन्तु तस्याः सृष्टेः स्तराः अनेकाः, भागवत शक्तेः सोपानानि अनेकानि। अस्मान् अङ्गरूपेण धारयतः अस्य व्यक्तजगतः शिखरे अनन्ततया सत् चित् शक्तिः आनन्दः, सच्चिदानन्दः इति वयं वदामः इति येषां लोकाः वर्तन्ते। तेषाम् उपरि श्रीमाता अनावृत शाश्वत शक्तिरूपेण अवस्थिता अस्ति। तत्र सर्वाणि भूतानि अनिर्वचनीये पूर्णत्वे अपरिवर्तनीये एकत्वे च वसन्ति। यतोहि तत्र सा निजभुजयोः तानि सर्वकालं सुरक्षितं धारयति। अस्माकं समीपतराः सन्ति सर्वाङ्गपूर्णं विज्ञानसृष्टेः लोकाः, येषु श्रीमाता विज्ञानमयी महाशक्तिः दिव्य सर्वज्ञ संकल्पस्य सर्वसमर्थ ज्ञानस्य च शक्तिः या निजमोघकार्येषु अज्ञानकार्येषु नित्यप्रत्यक्षा प्रक्रियामात्रे च सहजतया पूर्णत्वसम्पन्ना। तत्र सकलगतयः सत्यस्य पादन्यासाः, तत्र सर्वभूतानि दिव्यज्योतिषः अंशभूताः आत्मानः शक्तयः देहाश्च, तत्र सर्वेपि अनुभवाः प्रगाढ परमानन्दस्य सागराः परिप्लवाः कल्लोलाश्च। किन्तु सन्ति अत्र यत्र वयं निवसामः ते एतावता ऊर्ध्वे उपरि स्थाने यद् भवति तत्सर्वम् उक्तम्। इदानीं वयं यत्र निवसामः तत् स्थानस्य विषये वदन्ति। एतत् अज्ञानमयलोकाः एते। स्वचेतनायां निजोद्गमात् वियुक्तानां देह प्राण मनसां लोकाः। तेषु अर्धपूर्णकेन्द्रम् इयं पृथ्वी, अस्याः क्रमविकासश्च एका मार्मिकी निर्णायक प्रक्रिया। श्रीमाता सकलतमः संघर्ष त्रुटिभिः परिपूर्णाम् एनां पृथिवीं धारयति। तस्याः गुप्तलक्ष्यं प्रति प्रेरयति परिचालयति च। अज्ञानकेन्द्रेपि
तस्याः कार्यं कथं भवति इति अत्र वदन्तः सन्ति। अज्ञानमयस्य अस्य त्रिविधजगतः, तत्र इत्युक्ते मनः प्राणदेह, महाशक्तिरूपिणी श्रीमाता मध्यवर्ती स्तरम् एकम् अधितिष्ठति। तस्य उपरि अस्ति विज्ञानमय ज्योतिः, सत्यमय जीवनं, सत्यमय सृष्टिः, यत् सर्वम् अत्र अवतरणीयमस्ति। यत् सत्यजीवनं सत्यमय सृष्टिः यदस्ति तत्सर्वम् अवतरणीयमस्ति। इतोपि अधश्च अस्ति चैतन्यस्तराणाम् आरोहिणी अवरोहिणी च क्रमपरम्परा। इमे स्तराः द्विविधसोपानपथवत् आरोहणम् अरोहणमिव एकतः अधः जडतत्त्वस्य निर्ज्ञानतायाम् अवतीर्य तस्यां विलीयन्ते। अन्यतश्च प्राणहृदयमनसां प्रस्फुटनेन पुनरपि ऊर्ध्वं परमात्मनः अनन्ततां प्रति आरोहयन्ति। अस्माभिः एतत् ज्ञातव्यम्। अस्माकं मनसि एतत् नित्यं प्रचलति, कृपया अवगच्छन्तु। अस्माकं चिन्तने अधः पतनम् उपरि गमनम्। अधः पतनम् इत्युक्ते प्राणमनस्य देह एतत् त्रिभिः एव एतान् एव उपयुज्य वयं चिन्तनं कार्यं कुर्वन्तः भवामः। तद् विना हृदय तत्र आश्रित्य यदि चिन्तनं भवति अग्रे चिन्तनम् अपि भवति, तत् तत्र आरोहणं भवति। यत्किमपि श्रीमाता पश्यति अनुभवति स्वान्तरात् अभिवर्षति च तेनैव अस्मिन् ब्रह्माण्डे पार्थिवक्रमविकासे च यत् भवितव्यं तत्सर्वं निर्धारयन्ती सा तत्र देवानां परस्तात् अवतिष्ठते। तस्याः सर्वाः शक्तयः व्यक्तित्वमूर्तयः च कार्यार्थं तत्समक्षम् आविर्भवन्ति। तासाम् अंशसम्भूतिः सा अधस्तात् येषु निम्नलोकेषु प्रेषयति। माध्यस्य कार्याय मध्यमकार्यनिमित्तं शासनाय युद्धाय विजयाय येषां युगचक्रपरम्पराणां पुरोनयनाय परिवर्तनाय च अखिललोकशक्तीनां वैयष्टिक सामष्टिक कार्यदिशां निर्देशनाय च मध्यवर्तित्वम्। इमाः अंशसम्भूतयः एव ताः अनेकाः दिव्याः आकृतयः व्यक्तित्वमूर्तयश्च यासु जनाः श्रीमातरं नानानामभिः युगयुगान्तरेभ्यः पूजयन्ति। स्पष्टम् एतत् अस्माभिः अवगन्तव्यम्। तस्याः एव अंशाः सा किमपि कार्यं साधयितुं निर्दिष्टाः एव शक्तयः एताः। एतान् एव वयं भिन्नभिन्ननामभिः आह्वयन्तः स्मः। अपि च यथा सा आभिः नामभिः शक्तिभिः तासाम् अंशसम्भूतिभिश्च ईश्वरस्य विभूतिभ्यः मनांसि शरीराणि च प्रकल्पयति घटयति च तथैव सा एताभिः सा यान् सृष्टवती ताभिः स्वविभूतीनां शरीराणि मनांसि च सज्जीकरोति विनिर्माति च येन सा अस्मिन् स्थूलजगति मानवचेतनायाः छद्मवेशे च आत्मनः शक्तेः गुणस्य सन्निधेः च कामपि ज्योतिः कलां
प्रकाशयितुं पारयेत्। अस्याः पार्थिवलीलायाः पृथिव्याः परिणामाय सा यत् करोति तत् सा लीला। लीलायाः सर्वाण्यपि दृश्यानि तया रचितम् आयोजितं विश्वदेवान् स्वसहायकान् कृत्वा स्वयं च प्रच्छन्ननटी भूत्वा अभिनीतं नाटकम् इव। प्रच्छन्ननटी इत्युक्ते न दृश्यते, तत्र रहस्यरूपेण सा तिष्ठति, एतैः एतत् सर्वं कार्यं कारयति। अद्भुतः अस्ति विषयः। अतः एतत् वयं यद्यपि विषयः गभीरः अस्ति, एतत् अवगन्तुं प्रयत्नं कुर्मः। एतत् आचरणाय तत्र अध्ययनसमये सम्पूर्ण अवगमनाय अवश्यं वयं प्रयत्नं कुर्मः।